संपूर्ण वस्तु पुष्टस्तु भगवस्तु ब्राह्मणे भवतु अव्यामृतस्तु नागोंसुजगोहिरोऽव्यद्धरगोंसुजभ्यः व्रत तमस्सु जर्म प्रसुजः कविः उदग्रेस्तव शुक्राभ्राजन्त ईरदे आम शुद्धं शुद्धेन साम्ना शुद्ध शुद्धाभिरुतिभिः निधारय शुद्धो मम मध्ये सौम्यः शुद्धो रत्नानि दाशुषे वृत्राणि जिघ्नसे शुद्धो वाजो सुजासते ब्राह्मणे स्वमृदकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण राजावत्यं पवित्रम् तेर ब्रह्मविदो भजम् इन्द्रस्तु रेते सहमापुनादु यमो राजा प्रभुणाभिप्रादु प्राच्यान्त देवा अर्त्यजो वार्जयन्ताम् यो वैताम् ब्रह्मणो वेदामृतेन उदाम्बरे तस्मै ब्रह्मज ब्रह्मज आयुः कीर्तिम् व्रजान्ददुः नैवैनं प्रणयते ब्रह्मण आर्षज उद्धरे ब्रह्मणो वै सर्वा देवता सर्वाभिरेवैनं देवताभिरुद्धरते देवै देवतास्ताः सर्वा वेदविद ब्राह्मणैर्वसन्ते तस्मात् ब्राह्मणेभ्यो वेदविद्भ्यो दिवेदिभ्य नमस्कुर्या न श्रीलङ्केर्तये देता एव देवता प्रीणादिनन्दराजाय सर्वस्तोमोदरात्रवुत्तमहर्भवत् सर्वस्याब्जै सर्वस्य जित्यै सर्वमेव तेन आप्नोति सर्वं जयते शतञ्जेव शरदो वर्धमान इत्यपि निगमो भवति शतमिति शतं देर्घमायुर्मरुत एनावर्धयन्ति शतमेनमेव पानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं देर्घमायुः अवशोदुषाण कृतप्रदेको कृतयो निरेधे मधुजारुगव्यं पितेव पुत्रमभिरक्षत दिमौ पवयति झत्पदश्चत्पदः पवयति पवयति झत्पदस्त्वात्त्वा झत्पदस्त्वा पुनादु पुनादु त्वा झत्पदश्चत्पदस्त्वा पुनादु त्वा पुनादु पुनादु त्वा पुनात्वदेदु ्याहेदेत्याह मनोमन आहेदेत्याह मनः मनो वै वै मनो मनो वै छत्पदश्चत्पदर्वै मनो मनो वै छत्पदेः छत्पधर्मनसा मनसा छत्पधर्मनसैवैव मनसा छत्पदश्चत्पधर्मनसैव मनसैवैव मनसा मनसैवैनमेनमेव मनसा मनसैवैनौ एनं भवयति भवयत्येनमेनं भवयति वाक्पदर्वाक्पदः पवयत्येनमेनं भवयति वाक्पदेः वाक्पदस्त्वात्त्वा वाक्पदर्वाक्पदस्त्वा पुनादु पुनादु त्वा वाक्पदर्वाक्पदस्त्वा पुनादु त्वा पुनादु पुनादु त्वा पुनात्वदेदु पुनादु त्वा पुनात्वदे आह वाच वाच
चैवैव वाचः वाचैव एवैनमे नमे वैवैनं भवयते भवयत्येनमे वैवैनं भवयते भवयति देवो देवः भवयति भवयति देवस्त्वात्मा देवः भवयति भवयति देवस्त्वात् त्वा सविता सविता त्वा त्वा सविता पुनातु पुनातु त्वा सविता पुनातु पुनात्वितेति पुनातु पुनात्वित्याः हेति पुनातु पुनात्वित्याः